कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभाग श्रोतुं कौतूहलं मम कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः ब्रह्माण्ड विजयं नाम सर्वावयवरक्षणं पुरा दुर्वाससा दत्तं मत्स्यराजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं स्थिते च कवचे देहे नास्ति मृत्युश्च जीवनाम् अस्त्रे शस्त्रे जले वह्नौ सिद्धिस्ते नास्ति संशयः युद्धृत्वा पठनात् बाण शिवत्वं प्राप लीलया बभूवा शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः वीरश्रेष्ठो वीरभद्रो बभूवा धारणाद्यतः त्रैलोक्य विजयी राजा हिरण्यकशिपु स्वयं हिरण्याक्षस्य विजयी बभूवा धारणाद्यतः युद्धृत्वा पतनात् सिद्धो दूर्वासा विश्वपूजितः जैगिशव्यो महायोगी पतनात् धारणाद्यतः युद्धृत्वा वामदेवस्य देवलश्च वनस्वयम् अगस्तश्च पुलस्तश्च बभूवा विश्वपूजितः ॐ नमः शिवायेति च मस्तकं मे सदावतु ॐ नमः शिवायेति स्वाहा फालं सदावतु ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु ॐ ह्रीं श्रीं हुं शिवायेति नमो मे पातु नासिकम् ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु ॐ ह्रीं श्रीं हुं संहारकर्त्रे स्वाहा कर्णौ सदावतु ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु ॐ ह्रीं श्रीं महेश्वराय स्वाहा चादरं पातु मे सदा ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा तेषां सदावतु ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षसदावतु ॐ ह्रीं श्रीं क्लीं ऐं रुद्राय स्वाहा नाभिं सदावतु ॐ ह्रीं ऐं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा मृत्य सदावतु ॐ ह्रीं ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु ॐ ह्रीं ईश्वराय स्वाहा उदरं पातु मे सदा ॐ श्रीं क्लीं मृत्युञ्जयाय स्वाहा बाहु सदावतु ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करो मम ॐ महेश्वराय रुद्राय नितम्ब पातु मे सदा ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु सर्वेश्वराय सर्वाय स्वाहा सर्वं सदावतु प्राच्यं मां पातु भूतेश आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैऋत्यां स्थाणुरेव च पश्चिमे कण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरीशः पातु ऐशान्यां ईश्वरः स्वयम्
ऊर्ध्वे मृडः सदा पातु अधो मृत्युञ्जयः स्वयम् जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकि पातु मां प्रीत्या भक्तं सद्भक्तवत्सलः इति ते कथितं वत्स कवचं परमाद्भुतम् दशलक्षजपेनैव सिद्धिर्भवति निश्चितम् यदि सात्सिद्धकवचो रुद्रतुल्यो भवेत् ध्रुवम् तव स्नेहान् मया ख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाकोक्त मतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य कलां नार्हन्ति षोडशीम् कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धीशो मनोयायी भवेत् ध्रुवम् इदं कवचमध्यात्वा भजेद्यः शङ्करं प्रभुम् शतलक्षप्रजप्नोऽपि न मन्त्रं सिद्धिदायकः शिवस्य कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभाग श्रोतुं कौतूहलं मम कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः ब्रह्माण्ड विजयं नाम सर्वावयवरक्षणम् पुरा दुर्वाससा दत्तं मत्स्यराजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं स्थिते च कवचे देहे नास्ति मृत्युश्च जीवनाम् अस्त्रे शस्त्रे जले वह्नौ सिद्धिस्ते नास्ति संशयः युद्धृत्वा पठनात् बाण शिवत्वं प्राप लीलया बभूवा शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः वीरश्रेष्ठो वीरभद्रो बभूवा धारणाद्यतः त्रैलोक्या विजयी राजा हिरण्यकशिपु स्वयम् हिरण्याक्षस्य विजयी बभूवा धारणाद्यतः युद्धृत्वा पतनात् सिद्धो दूर्वासा विश्वपूजितः जैगिषव्यो महायोगी पतनात् धारणाद्यतः युद्धृत्वा वामदेवस्य देवलश्च वनः स्वयम् अगस्तश्च पुलस्तश्च बभूवा विश्वपूजितः ॐ नमः शिवायेति च मस्तकं मे सदावतु ॐ नमः शिवायेति स्वाहा फालं सदावतु ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु ॐ ह्रीं श्रीं हुं शिवायेति नमो मे पातु नासिकम् ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु ॐ ह्रीं श्रीं हुं संहारकर्त्रे स्वाहा कर्णौ सदावतु ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु ॐ ह्रीं श्रीं महेश्वराय स्वाहा चादरं पातु मे सदा ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा तेषां सदावतु ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षसदावतु ॐ ह्रीं
श्रीं क्लीं ऐं रुद्राय स्वाहा नाभिं सदावतु ॐ ह्रीं ऐं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा भृच सदावतु ॐ ह्रीं ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु ॐ ह्रीं ईश्वराय स्वाहा उदरं पातु मे सदा ॐ श्रीं क्लीं मृत्युञ्जयाय स्वाहा बाहु सदावतु ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करो मम ॐ महेश्वराय रुद्राय नितम्ब पातु मे सदा ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु सर्वेश्वराय सर्वाय स्वाहा सर्वं सदावतु प्राच्यं मां पातु भूतेश आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैऋत्यां स्थाणुरेव च पश्चिमे कण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरीशः पातु ऐशान्यां ईश्वरः स्वयम् ऊर्ध्वे मृडः सदा पातु अधो मृत्युञ्जयः स्वयम् जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकी पातु मां प्रीत्या भक्तं सद्भक्तवत्सलः इति ते कथितं वत्स कवचं परमाद्भुतम् दशलक्षजपेनैव सिद्धिर्भवति निश्चितम् यदि सात् सिद्धकवचो रुद्रतुल्यो भवेद्ध्रुवम् तव स्नेहान्मया ख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाकोक्त मतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य कलां नार्हन्ति षोडशीम् कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धीशो मनोयायी भवेद्ध्रुवम् इदं कवचमध्यात्वा भजेद्यः शङ्करं प्रभुम् शतलक्षप्रजप्नोऽपि न मन्त्रं सिद्धिदायकः शिवस्य कवचं ब्रूहि मत्स्यराजेन यद्धृतं नारायण महाभाग श्रोतुं कौतूहलं मम कवचं शृणु विप्रेन्द्र शङ्करस्य महात्मनः ब्रह्माण्ड विजयं नाम सर्वावयवरक्षणम् पुरा दुर्वाससा दत्तं मत्स्यराजाय धीमते दत्त्वा षडक्षरं मन्त्रं सर्वपापप्रणाशनं स्थिते च कवचे देहे नास्ति मृत्युश्च जीवनाम् अस्त्रे शस्त्रे जले वह्नौ सिद्धिस्ते नास्ति संशयः युद्धृत्वा पठनात् बाण शिवत्वं प्राप लीलया बभूवा शिवतुल्यश्च यद्धृत्वा नन्दिकेश्वरः वीरश्रेष्ठो वीरभद्रो बभूवा धारणाद्यतः त्रैलोक्या विजयी राजा हिरण्यकशिपु स्वयम्
हिरण्याक्षस्य विजयी बभूवाधारणाद्यतः युद्धृत्वा पतनात् सिद्धो दूर्वासा विश्वपूजितः जैगिषव्यो महायोगी पतनाधारणाद्यतः युद्धृत्वा वामदेवस्य देवलश्च वनस्वयम् अगस्तश्च पुलस्तश्च बभूवा विश्वपूजितः ॐ नमः शिवायेति च मस्तकं मे सदावतु ॐ नमः शिवायेति स्वाहा फालं सदावतु ॐ ह्रीं श्रीं क्लीं शिवायेति स्वाहा नेत्रे सदावतु ॐ ह्रीं श्रीं हुं शिवायेति नमो मे पातु नासिकम् ॐ नमः शिवाय शान्ताय स्वाहा कण्ठं सदावतु ॐ ह्रीं श्रीं हुं संहारकर्त्रे स्वाहा कर्णौ सदावतु ॐ ह्रीं श्रीं पञ्चवक्त्राय स्वाहा दन्तं सदावतु ॐ ह्रीं श्रीं महेश्वराय स्वाहा चादरं पातु मे सदा ॐ ह्रीं श्रीं क्लीं त्रिनेत्राय स्वाहा तेषां सदावतु ॐ ह्रीं ऐं महादेवाय स्वाहा वक्षसदावतु ॐ ह्रीं श्रीं क्लीं ऐं रुद्राय स्वाहा नाभिं सदावतु ॐ ह्रीं ऐं श्रीं ईश्वराय स्वाहा पृष्ठं सदावतु ॐ ह्रीं क्लीं मृत्युञ्जयाय स्वाहा भृच सदावतु ॐ ह्रीं ह्रीं श्रीं क्लीं ईशानाय स्वाहा पार्श्वं सदावतु ॐ ह्रीं ईश्वराय स्वाहा उदरं पातु मे सदा ॐ श्रीं क्लीं मृत्युञ्जयाय स्वाहा बाहु सदावतु ॐ ह्रीं श्रीं क्लीं ईश्वराय स्वाहा पातु करो मम ॐ महेश्वराय रुद्राय नितम्ब पातु मे सदा ॐ ह्रीं श्रीं भूतनाथाय स्वाहा पादौ सदावतु सर्वेश्वराय सर्वाय स्वाहा सर्वं सदावतु प्राच्यं मां पातु भूतेश आग्नेयां पातु शङ्करः दक्षिणे पातु मां रुद्रो नैऋत्यां स्थाणुरेव च पश्चिमे कण्डपरशुर्वायव्यां चन्द्रशेखरः उत्तरे गिरीशः पातु ऐशान्यां ईश्वरः स्वयम् ऊर्ध्वे मृडः सदा पातु अधो मृत्युञ्जयः स्वयम् जले स्थले चान्तरिक्षे स्वप्ने जागरणे सदा पिनाकी पातु मां प्रीत्या भक्तं सद्भक्तवत्सलः इति ते कथितं वत्स कवचं परमाद्भुतम् दशलक्षजपेनैव सिद्धिर्भवति निश्चितम् यदि सात् सिद्धकवचो रुद्रतुल्यो भवेद्ध्रुवम् तव स्नेहान्मया ख्यातं प्रवक्तव्यं न कस्यचित् कवचं काण्वशाकोक्त मतिगोप्यं सुदुर्लभम् अश्वमेधसहस्राणि राजसूयशतानि च सर्वाणि कवचस्यास्य कलां नार्हन्ति षोडशीं
कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः सर्वज्ञः सर्वसिद्धीशो मनोयायी भवेत् ध्रुवम् इदं कवचमध्यात्वा भजेद्यः शङ्करं प्रभुम् शतलक्षप्रजप्नोऽपि न मन्त्रं सिद्धिदायकः इति श्रीब्रह्मवैवर्ते महापुराणे ब्रह्माण्डविजयकवच प्रभाववर्णनं नाम 35 अध्यायः।